नमस्कार माझं नाव धनंजय गोखले अथर्व शीर्ष एक नियोजनात्मक सकारात्मकता या कोर्समध्ये प्रत्येक भागामध्ये त्या भागाची सुरुवात आपण अथर्व शीर्ष म्हणून करतो संपूर्ण अथर्व शीर्ष न म्हणता त्या भागामध्ये ज्या रुचा म्हटल्या जाणार आहेत तिथपर्यंत आपण अथर्व शीर्ष म्हणतो अथर्व शीर्ष ही मी मला करून दिलेली माझीच ओळख आहे मी माझ्यासाठी म्हटलेलं मला जाग करणार मला घडवणार मला स्थिर करणारं स्तोत्र म्हणजे अथर्वशीर्ष आपण केवळ शांत बसून ऐकलं तरी खूप उपयोग होईल वेळ मिळेल तेव्हा शांत बसा हेडफोन किंवा इयरफोन लावा आनंद घ्या हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलु इदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं मा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणातात् अवचोर्ध्वार्तात् अवाधरातात् सर्वतोमां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोषि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो अनिलो नभः त्वम् चत्वारिवाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं त्वमिन्द्र त्वम् अग्निः त्वं वायुः त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्म भुः भुव स्वः गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् कारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्यागणकऋषिः छन्दः गणपतिर्देवता ो गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाद्यौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमो नमः shanti shanti shanti